अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आभावे नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो प्रतिष्ठितां वेद प्रत्यावतिष्ठते तद्विष्णोर्बलमाहो कादित्यं परायणम् एको यद्धारयत्येवः रजति रोदसी बुभे वाताद्विष्णोर्बलमाहो कादित्यं परायणम् एको यद्धारयत्येवः राजाधिराजाय प्रसन्यसाहिने नमो वयं श्रवणाय कुर्मः समे कामाय मह्यम् आमे परो वै श्रवणो तथातो कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्परो नमः अन्तश्चरति भूतेषु गुहायां विष्णुमूर्तिषु त्वं यज्ञस्त्वं वशत्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं ज्योतिरसमृतं ब्रह्म जातवेदसे सुनवापसोमरातीतो निदहाति वेदः क्षणः दुर्गानि विश्वानादेव सिन्धुं दुरुतां जग्निः तामग्निवर्णां तपसा जलं देव वैरोचनीयं कर्मफले चतुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यमस्मान् स्वस्ति दुर्गानि विश्वा पुरुश्च मुद्रे बहुलानपुरुषे भवातवाकायतनय विसंयोः अग्ने कृणस्वा गणानास्वाकं भोज्यवदधनूनां वदनाजतकं सहमानमुग्रः